ಹೊಸಕೋಟೆ ತಾಲೂಕು ವೆಂಕಟಾಪುರ ಗ್ರಾಮದಲ್ಲಿ ನೆಲೆಸಿರುವ ಶ್ರೀ ವೀರಾಂಜನೇಯ ಸ್ವಾಮಿ ದೇವಾಲಯದ 12ನೇ ವರ್ಷದ ವಾರ್ಷಿಕೋತ್ಸವ ಪ್ರತಿಷ್ಠಾಪನೆ ಕುಂಭಾಭಿಷೇಕ ಮಹೋತ್ಸವದ ಸಂಪನ್ನ ವೆಂಕಟಾಪುರ ಗ್ರಾಮಸ್ಥರು, ಸುತ್ತಮುತ್ತಲಿನ ಗ್ರಾಮಸ್ಥರು ಈ ಪೂಜಾ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗವಹಿಸಿ ಪೂಜಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಯಶಸ್ವಿಗೊಳಿಸಿದರು. ವೆಂಕಟಾಪುರ ಗ್ರಾಮಸ್ಥರು ಹಾಗೂ ಭಕ್ತಾದಿಗಳು ಹಿರಿಯ ಮುಖಂಡರಾದ ರಾಮಚಂದ್ರಪ್ಪ, ರಾಮಾಂಜನಪ್ಪ, ನಾರಾಯಣಸ್ವಾಮಿ, ಲೋಕೇಶ್ ರವರ ನೇತೃತ್ವದಲ್ಲಿ ಈ ಪೂಜಾ ಕಾರ್ಯಕ್ರಮ ನೆರವೇರಿತು. 2 ದಿನಗಳ ಕಾಲ ಪುರೋಹಿತರ ತಂಡದಿಂದ ಸಾಂಪ್ರದಾಯಿಕವಾಗಿ ಭಕ್ತಿ ಶ್ರದ್ಧೆಯಿಂದ ಪೂಜಾ ಕಾರ್ಯಕ್ರಮಗಳು ನೆರವೇರಿದವು. ಈ ಸಂದರ್ಭದಲ್ಲಿ ವೆಂಕಟಾಪುರ ಗ್ರಾಮಸ್ಥರು, ಸುತ್ತಮುತ್ತಲಿನ ಗ್ರಾಮಸ್ಥರು ಶ್ರೀ ವೀರಾಂಜನೇಯ ಸ್ವಾಮಿ ದೇವಾಲಯದ ಪೂಜಾ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗವಹಿಸಿ ತೀರ್ಥ ಪ್ರಸಾದ ಸ್ವೀಕರಿಸಿ ದೇವರ ಕೃಪೆಗೆ ಪಾತ್ರರಾದರು. नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रं नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि। नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम् नमो शत्रुसंहारकं वज्रकायं नमो मारुतिं रामदूतं नमामि। नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रं नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि। नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजं नमो शत्रुसंहारकं वज्रकायं नमो मारुतिं रामदूतं नमामि। श्रीआञ्जनेयं नमस्ते। नमो ईश्वरांशं नमो लोकवीरं नमो भक्तचिन्तामणिं गदापाणिं नमो मारुतिं रामदूतं नमामि। नमो वानरेन्द्रं नमो विश्वपालं नमो विश्वमोदं नमो देवशूरम् नमो गगनसञ्चारितं पवनतनयं नमो मारुतिं रामदूतं नमामि। नमो रामदासं नमो भक्तपालं नमो ईश्वरांशं नमो लोकवीरं नमो भक्तचिन्तामणिं गदापाणिं नमो मारुतिं रामदूतं नमामि। श्रीआञ्जनेयं नमस्ते। प्रसन्नाञ्जनेयं नमस्ते। श्रीआञ्जनेयं नमस्ते। प्रसन्नाञ्जनेयं नमस्ते। नमो पापनाशं नमो सुप्रकाशं नमो वेदसारं नमो निर्विकारं। नमो निखिल सम्पूजितं देवश्रेष्ठं नमो मारुतिं रामदूतं नमामि। नमो कामरूपं नमो रौद्ररूपं नमो वायुतनयं नमो वानराग्रम्। नमो भक्तवरदायकम् आत्मवासं नमो मारुतिं रामदूतं नमामि। नमो पापनाशं नमो सुप्रकाशं नमो वेदसारं नमो निर्विकारम्। नमो निखिल सम्पूजितं देवश्रेष्ठं नमो मारुतिं रामदूतं नमामि। नमो कामरूपं नमो रौद्ररूपं नमो वायुतनयं नमो श्रीयाञ्जनेयं नमस्ते, प्रसन्नाञ्जनेयं नमस्ते, श्रीयाञ्जनेयं नमस्ते, प्रसन्नाञ्जनेयं नमस्ते। नमो रम्यनामं नमो भवपुनीतं नमो चिरञ्जीवं नमो विश्वपूज्यम्। नमो शत्रुनाशनकरं धीररूपं नमो मारुतिं रामदूतं नमामि। नमो देवदेवं नमो भक्तरत्नं नमो अभयवरदं।